ॐ अक चट त प ज स बा दु वै बि ह ख्यङ द्विजाग द्विजाग त्रोटय त्रोटय अधिप्त कुरु स्वा पापी पु पार्वती बुना खाखी खु खेचरी तथा सासी सु सप्तसती देव्या मन्त्र सिद्धि कुरुस्व मे। इदं मन्त्र जगति नैवेद्य गोपित रक्ष भावति। ॐ देव्या जय तद्विदं जगत्मादशक्त्यं निशेषः देवगणशक्तिसमूहमृत्या जस्या प्रभावतुलभुवनान्त ब्रह्माहरश्च नैव तुलबलञ्च जा चण्डिकाखिल जगत्परिपालयनाशाय चाशुभभयस्य मति करोति। जय श्री स्वयं सुखदिना भवान्येष लक्ष्मीः पापात्मन कृतध्यारुदसुबुधि श्रद्धा श्रद्धा कुलजन प्रभवस्य लज्जा ता त्वं नतः स्मं परिपालय देवी विश्वं। विश्वेश्वरी तु परिपासि विश्वं विश्वात्मिका धारयसीति विश्वम्। ॐ विशेषवन्द्या भवति भवति विशेषवन्द्या भवति भवन्ति विश्वस्रज त्वयि भक्तिनम्रः। ॐ देवी प्रपन्नाति हरे प्रसीद प्रसीद मार्ग जगदखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वत्तुमेश्वरी देवी चराचरस्य देवी प्रसाद परिमाय नोभि नोरिभीते नित्यं यथा सुरबधानुज सद्यः पापानि सकलगत प्रणमनयासु पातपगजनिश्चाजमहोपा सर्गं शरणागत दिनार्त परित्राणपरायणे। ॐ शरणागत दिनार्त परित्राणपरायणे सर्वस्याति हरे देवी नारायणी नमस्तुते। करोति सा नः शुभहेतुश्वरी शुभानि भद्राणि व्यन्तु चापदः सर्वस्वरूपे सर्वे सर्वशक्ति भयविस्त्रैण देवी दुर्गा देवी नमस्तुते। एतद्वान साध्यलोचनत्रयभूषितं पातु न सर्वभीतिव्याख्यात्यायनी नमस्तुते। ज्वालाकराळ मृत्युग्रमे शेषसुरसुदनं त्रिशूल पातु गो अभीते भद्रकाली नमस्तुते। रोगान शेषपहानांसि दुष्टा दुष्टा दुःसकल कामनाभीष्टानं त्वमाश्रितानं न विपदण त्वमाश्रितः प्रयन्ति। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवधात्री स्वाहा सुधा नमस्तुते।